उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् सङ्करस्य च कर्ता स्याम् उपहन्यामिमाः प्रजाः उत्सीदेयुः इमे लोकाः न कुर्याम् कर्म चेत् अहम सङ्करस्य च कर्ता स्याम् उपहन्याम् इमाः प्रजाः कुर्याम् कर्म चेदहम् न कुर्याम् कर्म चेदहम् शङ्करस्य च कर्ता स्याम् शङ्करस्य च कर्ता स्याम् उपहन्यामि प्रजा, प्रजा, मा प्रजाः उपहन्यामि मा उत्सीदेयुरिमे लोका न कुर्याम् कर्म चेदहम् उत्सीदेयुरिमे लोका न कुर्या कर्म चेदहम् शङ्करस्य च कर्ता स्यामुपहन्यामि माः प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्ता स्यामुपहन्यामि मा प्रजाः उत्सीदेयुरिमे लोका न कुर्यां कर्म चेदहम् शङ्करस्य च कर्ता स्यामुपहन्यामि मा प्रजा